हरिः ॐ। शान्त्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावदेभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषादात्मकं ब्रह्मतत्त्वं दत्तावत्पादि साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं तावत् प्राकृतप्रक्षयान्ते भ्रामे कल्पे याति मे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेतान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुक्ताभिदपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्ति वादालयवास विष्णो। अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुक्ताभिदपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्ति वादालय वास विष्णो। अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुक्ताभिदपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्ति वादालय वास विष्णो। स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ क्षमाशूर्णयन् आकूर्णज्जगदण्डकुण्डगुगरो घोरस्दवाभूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्बष्कर्षणशम्बपादसलितो अम्भोजपूर्विष्टरात्। आन्त्रानन्दधनो हरेणनु पुरा दैवासुरे शङ्करे त्वत्कृत्ताभिकर्मशेषवशतो एतेन यादा गतिं देशां भूतलजन्मनां दिदिभुवां भारेण दूरादिदा भूमिप्राप विरिञ्जमाश्रितपदं देवै पुरैवागतैः। तदनुनन्दममन्तशुपाश्वतं रूपपुरीं करधानकृते गदं शमवलोक्य जगाद भवत्पिता विदिदहं ससहाय जनोद्यमः। अयि सफलमुरारे पाणिजानुप्रसारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकुञ्चौ मञ्जुमञ्जीरशिञ्ज श्रवणकुतुकबाजौ सेरदुश्चारुवेगात्। तरलमधुकृद्वृन्दे बृन्दावनेदमनोहरे पशुपशुषुभिशाकं वत्सानुबालनलोपः हलधरसगो देव श्रीमन्विषेरिधारयन् कमलमुरलिवेत्रं नेत्राभिरामदनुद्युतिः। लोकनाथ कृष्ण गोपिका जना प्रमदशङ्कुला कृष्ण पङ्कजेक्षण अमृतधारया कृष्ण सम्प्लुता इव स्मितिततां तदोस् कृष्ण तत्पुरोगता। केशपाशधृतपिञ्जिका विदधि सञ्चलन् मकरकुण्डलं हारजालवनमालिका ललितमङ्गरागणसौरभं पीतचैलधृतकाञ्चि उदञ्जदंशुमणिनूपुरं रासकेलिपरिभूषितं दवगिरूपमीश कलयामहे। गत्वा शान्तिपनीं अथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सकमुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्थं दत्तयन् पाञ्चजन्यम्। कुचेलनामा भवदस्तदित्यतां कदस्य शान्तिबनिमन्दिरे द्विजः त्वदेकरागेण तनादिनिष्पृगो दिनानि निन्ये प्रशमे गृहाश्रमे। करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वडस्य पत्रस्य पुरे शयानं बालं मुकुन्दं मनसा स्मरामि। प्रे पश्यामि तेजो निपिटतरकला यावलीलोपनीयं बीयूषाप्लावितोकं तदनु तदुतरे दिव्यकैशोरवेशम्। सदुपनिषत् सुन्दरी मण्डलैष। नित्यं चित्तस्थितं मे भवनपुरपते कृष्णा कारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्द सन्दोगलक्ष्मीं। नित्यं चित्तस्थितं मे भवनपुरपते कृष्णा कारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्द सन्दोगलक्ष्मीं। नित्यं चित्तस्थितं मे भवनपुरपते कृष्णा कारुण्यसिन्धो निर्त्वा निःशेषतापान् प्रदिशतु परमानन्द सन्दोगलक्ष्मीं। त्वेता नारायणीयं श्रीदिषु च शृणुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैरिदमिक गुरुताम् आयुरारोग्यसौख्यं। त्वेता नारायणीयं श्रीदिषु सजनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैरिदमिक गुरुताम् आयुरारोग्यसौख्यं। त्वेता नारायणीयं श्रीदिषु सजनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैरिदमिक गुरुताम् आयुरारोग्यसौख्यं। श्रीहरे नमः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादक्षराणि च न्यूनानि साद्रिक्तानि क्षमस्व पुरुषोत्तम। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। सर्वं श्रीकृष्णार्पणमस्तु. ஒவ்வொரு வருஷமும் நாராயணம் டே செலிப்ரேஷன் குருவாயூரில் மிக சிறப்பாக நடக்கும். உங்கள் எல்லாருக்குமே தெரியும். போன வருஷம் 2023 செப்டம்பர் 6 ஆரம்பித்து டிசம்பர் 14 நிறைவடைந்தது. ஒவ்வொரு நாளும் ஒவ்வொரு தசகமாக பாராயணம் செய்து டிசம்பர் 14 அன்று 100வது தசகம் பாராயணம் செய்து பால் பாயாசத்துடன் நிறைவு செய்தோம். அந்த மாதிரி செய்யும்போது ஒவ்வொரு நாளும் அன்றைக்கு என்ன தசகம் பாராயணம் செய்கிறோமோ அதை எங்கள் வீட்டில் மலர்ந்த பூக்களால் அலங்கரித்து வைத்து பாராயணம் செய்தேன். அதை உங்களுடன் ஷேர் செய்வதில் மிகவும் மகிழ்ச்சி அடைகிறேன்.